व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतवृषदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीर्षः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुख पटले संबद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुख पटल संस्थापकः प्रबन्धकश्च समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। पूर्वदिने तावत् प्रथमाध्यायस्य तृतीयपादस्य भाष्यग्रन्थः पूर्णतां गतः। अद्य प्रथमाध्यायस्य चतुर्थपादस्य यद्भाष्यं तत्र विचारः क्रियते। तत्र प्रथमाह्निकं वर्तते एतस्य पादस्य। अत्र सूत्रं वर्तते नियमसूत्रम् आकाडारादेका संज्ञा इति। एतस्य सूत्रस्य अर्थः सिद्धान्तकौमुद्यां लघुसिद्धान्तकौमुद्यां समागतः। कडाराः कर्मधारये इत्यतः प्राक् एकस्य एकैव संज्ञा। अत्र अग्रे सूत्रं वर्तते कडाराः कर्मधारये। अत्र कडाराः कर्मधारये इति सूत्रं द्वितीयाध्यायस्य द्वितीयपादस्य 38तमं सूत्रं वर्तते। एतत् सूत्रं यद्वर्तते तत् कडारादयः शब्दाः कर्मधारये वा पूर्वं प्रयोज्याः अर्थात पूर्व प्रयोग विषय एतत् सूत्रस्य प्रयोजनमस्ति। फलतः इत्यस्मात् सूत्रात् प्राक् या आकडारादेका कडारः कर्मधारये इत्यतः प्राक् इत्येव लिखितम्। प्राक् इति अर्थः कथं समागतः? तो यत्र आङ् इति यः वर्तते अत् आ इति स अत्र मर्यादा अर्थे वर्तते। यतोहि आ इत्यस्य अनेके अर्थाः भवन्ति। ईषदर्थे क्रियायोगे मर्यादा अविधौ च यः एतमातं गीतं विद्यात् वाक्यस्मरणे औरंगितम् इति वाक्ये अत्र ईषदर्थे क्रियायोगे मर्यादा अभिविधौ मर्यादार्थे अभिविधौ भवति। तो तेन विना मर्यादा तत्सहितः अभिविधिः इति अभिविधि मर्यादयोः लक्षणस्य स्वीकारात् अत्र आकडारादेका संज्ञा इति सूत्रे आ इति यत् पदं वर्तते तत् मर्यादार्थकं वर्तते। अतएव कडाराः कर्मधारयः इत्यतः प्राक् इत्युक्ते वर्तते एकस्य एकैव संज्ञा इति सूत्रार्थः निष्पद्यते। अत्र प्रश्नः भवति
भाष्यकार पक्षतः एतस्य सूत्रस्य का आवश्यकता, यतो हि आकडारात् परा निरवकाशा च संज्ञा इष्यते। यदा युगपत् संज्ञयोः प्राप्तिः तत्र या परा भवेत् निरवकाशा च भवेत् सा भविष्यति सूत्रम् एतत्सूत्रं विनापि। तर्हि एतत्सूत्रस्य अत्र उपदेशस्य का आवश्यकता? विप्रसेदे परं कार्यं सूत्रं वर्तते एव, तत्सूत्रम् अत्र परा या संज्ञा सा भविष्यति, पूर्वा न भविष्यति। तत्र शंका भवति, यतो विप्रच्छेदे परं कार्यम् इष्यते, यत्र क्वचित् विप्रतिषेधः नास्ति तत्र कथं परस्य स्थितिर्भवेत्? निरवकाशा यदा भवति संज्ञे तत्र कथितमस्ति निरवकाशापि सावकाशां विशेष विहितत्वादेव बाधित्वा भविष्यति। निरवकाशापि सावकाशां विशेष विहितत्वादेव बाधित्वा भविष्यति। यथा भवति सर्वेभ्यो ब्राह्मणेभ्यो दधि दीयतां तक्रम कौंडिन्याय। यद्यपि दधिदानेपि तक्रदानस्य बाधा नास्ति, तथापि तक्रदान रूपकार्यस्य विशेष विहितत्वात् तक्रदानेन दधिदानस्य बाधा भवति। तेन कौंडिन्याय तक्रम दीयते, अन्येभ्यः ब्राह्मणेभ्यः दधि दीयते इति निष्पद्यते। एवमेव यत्र एका संज्ञा सावकाशा पूर्वा संज्ञा या वर्तते सावकाशा, परा संज्ञा सावकाशा पूर्व संज्ञा निरवकाशा वर्तते, तत्रापि सावकाशां तत्र पूर्वां बाधित्वा निरवकाशा या परा संज्ञा वर्तते सा भविष्यति एव रूपेण तत्र कथितमस्ति। परतः सूत्रस्य आवश्यकता नास्ति इति विचारः भवति। इति धियैव किमर्थमिदमुच्यते इति भाष्यकारस्य कथनं वर्तते। एतस्मिन् विषये कात्यायनः एतस्य सूत्रस्य प्रयोजनं प्रस्तौति। अन्यत्र संज्ञा समावेशात् नियमार्थं वचनम्। तत्र अन्यत्र अन्यस्थलेषु उभयोः संज्ञयोः समावेशः दृश्यते। तादृशः समावेशः अत्र व्याकरणशास्त्रे न भवेत्। एकस्य एकैव संज्ञा स्यात्। एतदर्थं नियमार्थम् एतत् सूत्रं वर्तते इति भगवता कात्यायनेन प्रतिपादितम्। तस्यैव विश्लेषणं भाष्यकारः पतञ्जलिर्वदति। अन्यत्र संज्ञा समावेशो भवति। अन्यत्र को? अन्यत्र लोके व्याकरणे च। लोके तावत् इन्द्रः शक्रः पुरुहूतः पुरन्दरः कन्दुः कोष्ठः कुशूलः। अर्थात एकस्यैव इन्द्रस्य वाचकाः अनेकाः संज्ञाः सन्ति। यथा इन्द्रः इति, शक्रः इति, पुरन्दरः इति, पुरुहूतः इति। एवं एकस्यैव कुशूलस्य द्रव्यस्य वाचकाः वाचिकाः अनेकाः संज्ञाः सन्ति। कन्दुः, कोष्ठः, कुशूलः इति। एवं यदा एकस्य द्रव्यस्य बह्व्यः संज्ञाः भवन्ति लोके इत्थं दृश्यते। व्याकरणेऽपि तथैव वर्तते। यथा कर्तव्यं, कृत्यं, हर्तव्यं, भृत्यम्। अत्र तव्य प्रत्ययः अपि वर्तते, तव्यत् प्रत्ययः अपि वर्तते, अनियर् प्रत्ययः अपि वर्तते। तस्यैव कृते हर्तव्यम् इत्येव भवति, हरणीयम् इत्यपि भवति, भृत्यमपि भवति, कृत्यमपि भवति, करणीयमपि भवति, कार्यमपि भवति। अत्र एकस्यैव अर्थस्य बोधनाय तत्र
अनेके प्रत्ययाः कृत प्रत्ययाः कृत्यवृत्तयः कथिताः सन्ति। तो तेषां समेषां तत्र कर्तव्यं कर्तव्यं कृत्यं करणीयम् इत्यादि संज्ञानां समावेशः दृश्यते लोके। अत्र एवमेव तत्र कर्तव्यम् इत्यस्य संज्ञाद्वयं भवति, कृत संज्ञापि भवति, कृत्य संज्ञापि भवति। अत्र संज्ञाद्वयं भवति। अत्र कृत्य संज्ञा या भवति सा संज्ञा एतदर्थं भवति यत् अत्र भावे कर्मणि वा सह प्रत्ययः भवेत्। कृत संज्ञा भवति कृत्तद्धित समासाश्च इति सूत्रेण प्रातिपदिक संज्ञा भवेत्। तेन येषां तव्यदादीनां या तत्र कृत संज्ञा कृत्य संज्ञा इति संज्ञा द्वयं भवति, तेन ज्ञायते व्याकरणेपि एकस्य अनेकाः संज्ञाः भवन्ति, लोकेपि एकस्य अनेकाः संज्ञाः भवन्ति। तत्र समावेशोऽपि दृश्यते। तेषां तासां संज्ञानां समावेशस्य आवश्यकता अपि प्रतिपादिता वर्तते। यथा पूर्वस्माभिः उक्तं तस्य कृत संज्ञा भवति प्रातिपदिक संज्ञा विधानाय, अथ च तस्य कृत्य संज्ञा भवति भावे कर्मणि च तस्य प्रत्ययस्य विधानाय। एवमेव एकस्य प्रदेशस्यापि अनेकाः संज्ञाः भवन्ति। पाञ्चालः, वैदेहः, वैदर्भः, एवं प्रत्यय तद्धित तद्राज संज्ञानां समावेशः भवति। प्रत्यय संज्ञा, तद्धित संज्ञा, तद्राज संज्ञा एवं प्रत्ययस्यापि तत्र भवति। प्रत्ययस्य अन्यत्रापि संज्ञा समावेशात् एतस्मात् कारणात् आकारादि संज्ञानां समावेशः प्राप्तः। यथा व्याकरणे एकस्य प्रत्ययस्य तद्धित संज्ञा भवति, प्रत्यय संज्ञा भवति, तद्राज संज्ञा भवति। यदा इत्थं बहुषु स्तरेषु संज्ञानां समावेशः दृश्यते, अत्र संज्ञानां समावेशः प्राप्नोति। इष्यते च एकस्य एकैव संज्ञा स्यात्, तत्र प्रयत्नं विना न तथा भवितुमर्हति। तच्चान्तरेण यत्नं न सिद्ध्यति इति भाष्यकारः प्रतिपादयति। अतः नियमार्थं यत्र कडाकार कडाराः कर्मधारये इत्यतः प्राक् एकस्य एकैव संज्ञा भवेत्, संज्ञाद्वयं संज्ञात्रयं न भवेत्। एतदर्थं नियमार्थं आकडारादेका संज्ञा इति सूत्रम् आवश्यकं वर्तते। एतदेव एतस्य सूत्रस्य मुख्यं प्रयोजनं वर्तते इति धिया एवं अर्थम् इदमुच्यते इति भूत्वा भाष्यकारेण प्रतिपादितम्। अत्र प्रश्नः भवति, भवतु नाम भवता एतत्सूत्रस्य प्रयोजनम् अत्र दत्तम्, किन्तु प्रश्नः भवति किम् एतस्य सूत्रस्य वस्तुतः प्रयोजनमस्ति न वा? अस्ति प्रयोजनम् एतत् इति भगवता भाष्यकारस्य प्रश्नः। उत्तरमपि तथैव, किं तर्हि इति, अर्थात् अवश्यमेव एतस्य सूत्रस्य प्रयोजनं वर्तते। कथं तु एतत् सूत्रं पठितव्यं? यदा सूत्रम् आवश्यकं वर्तते तदा एतस्य सूत्रस्य स्वरूपद्वयं प्रसिद्धं वर्तते। प्रथमं स्वरूपं वर्तते आकडारादेका संज्ञा इति, द्वितीयं स्वरूपं वर्तते प्राकाडारात् परं कार्यमिति। तत्र प्राकडारात् परं कार्यम्
इत्यपि भगवतः पाणिनेः केचन शिष्याः इत्थं प्रतिपादयन्ति, इत्थं विचारयन्ति, केचन आकडारादेका संज्ञा इति एतस्य स्वरूपम् अस्ति इति इत्यपि विचारयन्ति। इति धिया अत्र प्रश्नः कथं एतत् सूत्रं पठितव्यं, किम् आकडारादेका संज्ञा इति आहुषित प्राकडारात् परं कार्यम् इति सूत्रस्य स्वरूपं स्यात्। प्रश्नः अत्र भवति कुतः पुनरयं सन्देहः। यतोहि सन्देहस्य विषये कोटिद्वयावगाहि ज्ञानं संशयः इति विचारितमस्ति। अत्र आकडारादेका संज्ञा इत्यपि स्वरूपं प्रसिद्धं, प्राक्काडारात् परं कार्यम् इत्यपि स्वरूपं प्रसिद्धम्। अत्र कोटिद्वयावगाहि ज्ञानं भवति इति कृत्वा एतस्य सूत्रस्य कीदृशं स्वरूपं स्वीकार्यं भवेत् इति प्रश्नः। कुतः पुनः अयं सन्देहः इति विषये भाष्यकारः प्रतिपादयति। उभयथा हि आचार्येण शिष्याः सूत्रं प्रतिपादिताः। अत्र केचित् आकडारादेका संज्ञा इति, केचित् प्राक्काडात् परं कार्यमिति। एतस्य भाष्यस्य आशयं विचारयन् कैयटः प्रतिपादयति। तत्र गुणदोष विचारः कर्तव्यः इत्यर्थः। अर्थात् आकडारादेका संज्ञा इति सूत्र विषये तत्र गुणाः दोषाश्च सन्ति, अथवा प्राकारात् परं कार्यम् इत्यत्र गुणाः दोषाश्च सन्ति। एतस्मिन् विषये तत्र चर्चा भवति। तत्र एका संज्ञा इत्यस्मिन् पाठे क्वचित् संज्ञा समावेशार्थः यत्नः कर्तव्यः इति तत्र विचारः कैयटदृष्ट्या। परं कार्यम् इत्यस्मिन् पाठे तु समावेशः सिद्ध्यति इति तत्र विचारः। तत्र एका संज्ञा अर्थात् कडारात् एका संज्ञा इति सूत्र विषये क्वचित् संज्ञा समवेशार्थः यत्नः कर्तव्यः, संज्ञा समवेशार्थः यत्नः कर्तव्यः, नियम रूपः यत्नः कर्तव्यः। परं कार्यम् इति पाठे तत्र नियमः स्वयमेव समावेशितः वर्तते, अतः किमपि तत्र अधिकतया करणीयं नास्ति। तो अत्र हि पाठे अयम् अर्थात् प्राकाडारात् संज्ञाख्यं कार्यं परं भवति इति तत्र सिद्ध्यति। संज्ञा प्रकरणात् संज्ञैव अत्र सूत्रे कार्यशब्देन विवक्षिता। परं कार्यं नाम परं संज्ञाकार्यं, परं संज्ञाकार्यं भवति। यतोहि यादृशः प्रसङ्गः तादृशमेव अर्थं तत्र स्वीकुर्वन्ति व्याख्याकाराः। अत्र प्रसङ्गः कस्याः वर्तते? संज्ञायाः। अतः कार्यपदेनापि संज्ञायाः ग्रहणं भविष्यति इति तात्पर्यं वर्तते। संज्ञा प्रकरणात् संज्ञैवत्र सूत्रे कार्यशब्देन विवक्षिता। तत्र यस्याः संज्ञायाः परस्याः पूर्वया बाधा प्राप्नोति। तत्र यस्याः संज्ञायाः परस्याः पूर्वया बाधा प्राप्नोति सा परा अनेन भाव्यते, अनेन सूत्रेण भाव्यते, विधीयते इत्यर्थः। एवं रीत्या प्राकारात् परं कार्यम् इति यत् स्वरूपम् अस्माभिः स्वीकृते चेत् तत्र यस्याः संज्ञायाः परस्याः पूर्वया बाधा प्राप्नोति सा परा अनेन भाव्यते सूत्रेण। एवं रीत्या परस्य भावनार्थम् एतस्य सूत्रस्य सत्त्वात् एतत् सूत्रं विध्यर्थं भवति, न तु नियमार्थम्।
एतदेव परसंज्ञा विधानम ज्ञापकम अत्र प्रकरणे संज्ञानां बाध्यबाधक भावः भवितुमर्हति। तेन परानवकाशया सावकाशा पूर्वा बाध्यते इति नियमः भवति। द्वयोश्च सावकाशो विप्रतिषेधे परया पूर्वा बाध्यते इत्येतत् अत्र विचारः भवति इति प्रतिपादितम् अत्र कैयटेन। नागेशभट्टः अत्र गुणदेश विषये प्रतिपाद्यते। किं संभवमात्रेण द्विधा पाठः अथा स्वरसात् इति विवेक्तुं तद्विचारः कार्यः इति भावः इति तत्र एतस्य व्याख्यानं कृतवान् कैयटग्रन्थस्य। यत्नः इत्यस्य ज्ञापकाश्रयण चकारादिरूपः एवं रूपेण एतस्य यत्नः इति भवति। यद्यपि परं कार्यम् इति पाठेऽपि सूत्राणाम् अन्यथा पाठः कार्यः तथापि तत्र च न वर्णगौरवं नापि प्रतिपत्तिगौरवम् इति न सदोषः। अर्थात् अत्र आकडारादेक संज्ञा इति पाठे प्राकडारात् परं कार्यम् इत्यत्र पाठे तत्र गौरवं तादृशं नास्ति। वर्णगौरवं तत्र न गौरवं नापि प्रतिपत्तिगौरवम् इति अत्र दोषः नास्ति। उभयोः पाठः स्वीकर्तुं शक्यते। कार्यशब्देन संज्ञात्येव नोक्तम् उत्तरत्र अनन्वयात् यद्यपि अन्यत्रापि कार्याणि अत्र सन्ति वचन पुरुष नियम पूर्व निपातादयः तथापि तेषां केनापि बाध प्रसक्त्यभावात् बाधित प्रवृत्तये चैतसूत्रत्वात् सूत्रसत्वात् तल्लाभः इति भावः इति कार्यशब्देन संज्ञा उच्यते तस्य तात्पर्यम्। एवं रूपेण भाष्य तत्र कैयट ग्रन्थः एव व्याख्यातः उद्योतकारेण स्वकीयं मतं न प्रदर्शितम् एतेन। अतएव अत्र भाष्य ग्रन्थः अत्र भवति। भवतु न उभयोः सूत्रयोः स्थितिः भवता प्रतिपादिता। अत्र कश्चात्र विशेषः भवतु न आकडारादेका संज्ञा इत्येव सूत्रस्वरूपम् अस्तु अथवा प्राक्काडारात् परं कार्यम् इत्येव सूत्रं वा अस्तु कश्चात्र विशेषः तत्रोच्यते तत्रैक संज्ञाधिकारे तद्वचनम्। अर्थात् आकडारादेका संज्ञा इति सूत्रस्वरूपं स्वीक्रियते चेत् तत्र एक संज्ञाधिकारे तद्वक्तव्यम्। अर्थात् आकडारादेका संज्ञा इति नियमार्थम् एतत् सूत्रं वक्तव्यम् इत्यर्थः। किम् एका संज्ञा भवति अत्र अनया रीत्या एतस्य नियमार्थत्वं सिद्ध्यते। एका संज्ञा इति पाठे अत्र गौरवं प्रतीयते। ननु च यस्यापि परं कर्तव्यं तेनापि परग्रहणं कर्तव्यं भवति। अर्थात् अत्रापि यथा अत्र एका संज्ञा इत्युच्यते तदेव प्राकारात् परं कार्यम् इत्यत्र परं कार्यम् इति भवति। तत् गौरवम् अपि सामान्यम्। तत्रोच्यते परार्थं मम भविष्यति प्रतिषेधे च इति। तत्र यतोहि प्राकारात् परं कार्यम् इति पर शब्दस्य प्राबल्य विषये विप्रतिषेधे परं कार्यम् इति सूत्रे प्रतिपादितम्। फलतः तत्र प्रतिपादितत्वात् तस्यैव स्मरणम् अत्र अनेन क्रियते। तत्र अपूर्वस्य प्रतिपादनस्य अभावात् अत्र गौरवं नास्ति इति। ननु च यस्य परं कार्यं तेनापि परग्रहणं कर्तव्यम् इति वाक्येन प्रतीयते। अत्र भाष्यकारः प्रस्तौति परार्थं मम भविष्यति विप्रतिषेधे च इति एवं रूपेण प्रतिपादयति। अत्र एक संज्ञावादी सोऽपि कथयति अस्माकं पक्षेऽपि गौरवं नास्ति। प्रथमः पक्षः एका संज्ञा अर्थात् आकडारादेका संज्ञा इति सूत्रस्य स्वीकारः प्रथमः पक्षः। द्वितीयः प्राकाडारात् परं कार्यम् इति सूत्रस्य स्वीकारः द्वितीयः पक्षः। तत्र एक संज्ञावादी कथयति
ममापि तर्हि एक ग्रहणं परार्थं भविष्यति। अस्माकं यः एका संज्ञा इति ग्रहणं वर्तते तत् किमपि भिन्नं तस्य स्वरूपं नास्ति। स्वरूपाणाम् एक शेष विभक्तौ इत्यत्र एक ग्रहणं वर्तते, तत्रापि एकः शेषः भवति, एकः शेषः इति परः शेषः भवति। मम तर्हि एक ग्रहणं परार्थं भविष्यति रूपाणाम् एक शेषे विभक्तौ इति संज्ञाधिकारश्चायम्। अत्र संज्ञाधिकारः यतोहि प्रथमाध्यायः यः वर्तते तत्र प्रायः संज्ञासूत्राणि एव अधिकानि सन्ति, तत्र सहायकत्वेनैव नियमसूत्राणि परिभाषासूत्राणि वर्तन्ते। फलतः अत्र संज्ञाधिकारस्य स्वरूपम् अधिकं वर्तते कृत्वा संज्ञाधिकारश्चायम् इति कथनं वर्तते भगवतः भाष्यकारस्य। तत्र किमन्यत् शक्यं विज्ञातुम् अन्यतदा संज्ञायाः। अतः अत्र एकेन एक शब्देन एका संज्ञा इत्यत्र संज्ञायाः स्वरूपं कुत्र गृहीतं स्यात् तत्र एतद् वाक्यम् आकडारादेका इत्येव सूत्रमस्ति। संज्ञा इत्यस्य ग्रहणं तु प्रसंगात् भविष्यति। तत्र एकाका किम् एका संज्ञा भवति इति एतत् सूत्रस्वरूपं सिद्ध्यति। फलतः अत्रापि न कश्चन तत्र किं तत्र गौरव विशेषः नास्ति अत्रापि। एवम् अत्र प्रश्नः भवति अत्र आकडारादेका इत्यत्र स्त्रीत्वेन निर्देशः कथं क्रियते? तदा उच्यते संज्ञाधिकारादेव। संज्ञाधिकारस्य अत्र सत्त्वात् अत्र एका इत्यनेन संज्ञायाः ग्रहणं भवेन्नाम इति कृत्वा एक इति स्त्री प्रत्ययान्तः शब्दः अत्र दत्तः वर्तते, एका संज्ञा भवति। तो अत्र एतस्मिन् विषये कात्यायनः वक्ति अंगसंज्ञया भवपदसंज्ञयो रसमावेशः चेत् अत्र एका संज्ञा इत्युच्यते। अत्र एका संज्ञा इति पक्षे दोषः। कः दोषः? तत्र अंगसंज्ञया भवसंज्ञायाः पदसंज्ञायाः समावेशः न भवितुमर्हति। तत्र यदंगम भम इत्युच्यते, अंगसंज्ञकं यत् भम भवति अर्थात भवसंज्ञकं भवति। एवं तत्र पदान्तस्य अंगस्य दीर्घः, तत्र पदसंज्ञा अंगसंज्ञा उभयोः समावेशः कथं स्यात्? भवसंज्ञा अंज्ञासंज्ञयोः अत्र समावेशः कथं स्यात्? अंगसंज्ञा भवपदसंज्ञयोः असमावेशः स्यात्। तत्र का हानिः? प्रश्नः भवति। अंगसंज्ञा भवपदसंज्ञयोः समावेशः न प्राप्नोति। यथा सर्पिष्कः वार्हिष्कः याजुष्कः धानुष्कः। अत्र सर्पिषु वर्हिष् यजुष् धनुष् शब्दात् अत्र ठक् प्रत्ययः ईश्वरस्तात् क इत्यनेन क इति आदेशः कित्वात् आदिवृद्धिः सर्पिष्कः वार्हिष्कः याजुष्कः धानुष्कः इति रूपं भवति। अत्र अंगसंज्ञायाः अभावात् अत्र अंगस्य आदिवृद्धिर्भवति। अत्र आदिवृद्धिः कथं स्यात्? तत्र भवसंज्ञा भवति, यतोहि अत्र भवसंज्ञा विधायकं सूत्रं यत् वर्तते तत् यचि भव यकारादिषु अजादिषु स्वादिषु सर्वस्थानेषु पूर्वं भवसंज्ञं स्यात् सूत्रात्। अत्र भवसंज्ञायाः प्राप्तिर्भवति। भवसंज्ञापि भवति अंगसंज्ञा भवति। यस्मात् प्रत्यय विशिष्टादि प्रत्ययं यः प्रत्यय अस्मात् कृततादि शब्दस्वरूपं तस्मिन् अंगं स्यात्। भवसंज्ञायाः अपि प्राप्तिर्भवति, भवसंज्ञायाः अपि विधानं भवति
अंगसंज्ञा विधानं भवति। इत्थं द्वयोः संज्ञयोः समावेशः च न स्यात्। तत्र सार्पिष्कः बार्हिष्कः धानुष्कः याजुष्कः इत्यादि रूपाणां सिद्धिरेव न स्यात्। एवं बाभ्रव्यः माण्डव्यः अत्र यत् प्रत्ययः भवति, अत्रापि यत् प्रत्ययमादाय अत्र भवसंज्ञा भवति, यत् प्रत्ययमादायैव अत्र अंगसंज्ञा भी भवति। तेन अत्र बाभ्रव्यः इति माण्डव्यः इति भवति। अनवकाशे भवपदसंज्ञे अंगसंज्ञां बाधेयाताम्। अत्र अंगसंज्ञायाः लक्ष्यं तत्र अधिकं वर्तते, व्यापकं लक्ष्यं तत्र। भवसंज्ञायाः पदसंज्ञा अत्र व्याप्यं लक्ष्यं वर्तते। फलतः भवसंज्ञा अनवकाशः भवति, पदसंज्ञा अनवकाशः भवति। अनवकाशे भवपदसंज्ञे अंगसंज्ञां बाधेयाताम्। फलतः यत्र अंगम् उद्देश्य कार्यं भवति, भवसंज्ञाम् उद्देश्य पदसंज्ञां च उद्देश्य कार्यद्वयं प्राप्नोति, तदा अत्र दोषः स्यात्। अत्र कथम् अत्र कार्यं भवितुमर्हेत् इति विचारः। एतस्मिन् विषये तत्र कैयटग्रन्थोऽपि द्रष्टव्यः। कीदृशं प्रतिपादनं कैयटस्य अत्र वर्तते। कैयटः कथयति असत्याम् अंगसंज्ञायाम् अंगस्य उच्यमाना वृद्धिर्न स्यात्। अंगसंज्ञा च कर्तव्यम् इत्यादि सावकाशः यत्र पूर्वस्य भवपदसंज्ञेन स्तः, तत्र अंगसंज्ञा चरितार्थः वर्तते। अतः अत्र धानुष्कः सार्पिष्कः इत्यादिषु दोषः। तत्र प्रश्नः भवति, ननु तद्दे शचामादेः किति च इति अंगस्य वृद्धिविधान सामर्थ्यात् समावेशः भविष्यति। यतो हि अंगस्य वृद्धिविधानं भवति, अंगसंज्ञा चेत् बाधिता स्यात्, तर्हि यदि वृद्धिविधानं न स्यात् इति वृद्धिविधान सामर्थ्यात् सूत्रसामर्थ्यादृश परिकल्पनं कर्तुं शक्यते। अतः अत्र सूत्रारंभ सामर्थ्यात् अत्र अंगसंज्ञायाः भवसंज्ञायाः सह समावेशः भवितुमर्हति। उच्यते नैतदस्ति। वचनात् अनंगस्य वृद्धिः स्यात्। यतो हि अत्र वचनं यादृशं वर्तते, अंगसंज्ञां विनैव आदेः अचः वृद्धिः स्यात्। किमर्थम् अत्र अंगसंज्ञा समावेशस्य? वचनात् अनंगस्य वृद्धिसंज्ञा स्यात्, वृद्धिः स्यात्। ततश्च देवदत्तो गार्ग्यः इत्यत्रापि यहीं परतः देवदत्तादेः समुदायस्यापि वृद्धि प्रसज्यते। यत्र अंगस्यापि स्यात् तर्हि देवदत्तो गार्ग्यः इत्यत्र देवदत्त घटकस्य एकारस्य अत्र वृद्धौ सत्यां दैवदत्तो गार्ग्यः इति रूपं भवेत्। यथा दित्यभस्यापि अनुबंधकरण सामर्थ्यात् ऊर्ध्वान् इत्यादौ टिलोपः। कथमत्र स्यात्? तत्र उदाहरणत्वेन यथा यदा डित् कश्चन प्रत्ययः भवति, ऋत्व सामर्थ्यात् अनुबंधकरण सामर्थ्यात् डित्वात् अभस्यापि अनुबंधकरण सामर्थ्य ऊर्ध्वान् इत्यादौ टिलोपः भवति। तथा अत्रापि तथा भवितुमर्हति। अतः इत्थं तत्र ज्ञापयितुं शक्यते। अनन्तरमुच्यते परवचने हि नियमानुपत्तेः उभय संज्ञा भावः। तो परवचने हि नियमात् यदा परवचनं क्रियते तदा नियमानुपत्तेः, नियमस्य अनुपत्तेः सत्त्वात् उभय संज्ञा भावः, उभय संज्ञा अत्र न भविष्यति। यस्य पुनः परम कार्यं नियमानुपत्तेः तस्य उभयोः संज्ञयोः भावः सिद्धः। यस्य पुनः परम कार्यो नियमानुपत्तेः, नियमानुपत्तेः से परम कार्यं सिद्धं भवति, तस्य उभयोः संज्ञयोः भावः सिद्धः भवति। कथं? पूर्वे तस्य भवपद संज्ञे परा अंग संज्ञा, पूर्वं यदा भव संज्ञा भवति, पश्चात् पद संज्ञा भवति, अनन्तरं तत्र अंग संज्ञा भवति। अतः अत्र उभयोः संज्ञयोः विषये तत्र तादृशी तत्र युगपत् प्राप्तिर्नास्ति। युगपत् प्राप्त्यभावात् अत्र परा भवतु अत्र अथवा तत्र पूर्वा भवति इत्यत्र न स्यात्।
यदा परयोः संज्ञयोः इति स्थिति तदा पूर्वं परा तत्र अंग संज्ञा वर्तते भ पद संज्ञे प्रबाध्य परा अंग संज्ञा भवति अनन्तरं तत्र भा संज्ञा भवतु अतः अत्रापि न कश्चन दोषः इति वक्तुं शक्यते कस्यचित् एतत् कथनं वर्तते तत्रोच्यते कथम् एवं समक्षति यस्मात् प्रत्यय विधिस्तदादि प्रत्ययंगम इति सूत्रेण अत्र अंग संज्ञा क्रियते पद संज्ञा विधायकानि सूत्राणि सन्ति सुप्तिगन्तं पदम न के सिति च स्वादिष् सर्वनाम स्थाने इतानि सूत्राणि सन्ति एवं तत्र भसंज्ञा विधायकं सूत्रं वर्तते यचि भम अत्र सुप्तिगन्तं पदम न के सिति च स्वादिष् सर्वनाम स्थाने यचि भम इत्यस्य अन्ते तत्र यस्मात् प्रत्यय विधिस्तदादि प्रत्ययंगम इति सूत्रं वर्तते अत्र आरंभ सामर्थ्यात् पूर्वं भव संज्ञा पद संज्ञे च भवतः परम कार्यत्वात् अंग संज्ञा भविष्यति अतः कश्चन न दोषः अत्र प्राक् कडारात् परम कार्यम इति सूत्रस्य स्वरूपस्य स्वीकारे इति कथनस्य आशयः वर्तते भाष्यकारः पुनः आक्षिपति ननु च यस्यापि एक संज्ञाधिकारः तस्यापि अग संज्ञा पूर्विका भपद संज्ञे पूर्विके भपद संज्ञे भवतः कथनं यद्वर्तते यत् प्राक्कडारात् परम कार्यम इति सूत्र स्वरूप स्वीकारे न कश्चन दोषः पूर्वं तत्र भ आरंभ सामर्थ्यात् भपद संज्ञे भवतः अनन्तरं परकार्यात् अंग संज्ञा भविष्यति किन्तु आकर्डारादेक संज्ञा इति यस्य पक्षः वर्तते तस्मिन् पक्षेपि यत्र एक संज्ञाधिकारः यस्य पक्षः तस्य विषयेपि अंग संज्ञा पूर्विके भवपद संज्ञे भवतः पूर्वं भव संज्ञा अथवा पद संज्ञा स्यात् अनन्तरं तत्र अंग संज्ञा स्यात् तत्र प्रश्नः भवति कथं तत्र भवितुमर्हति तथा उच्यते अनुवृत्तिः क्रियते ततः तत्पूर्वकत्वं लभ्यते अंगम स भपद संज्ञम अंगम सत् भसंज्ञम भवति अंगम सत् पद संज्ञम भवति इत्यर्थः तत्र कर्तुं शक्यते अतः तत्रापि न दोषः इति कस्यचित् कथनं वर्तते कस्यचित् नाम एक संज्ञावादी इत्यस्य मते अत्र दोषः दीयते पर्यायः प्रसज्येत अत्र पर्यायः स्यात् कदाचित् अंग संज्ञा स्यात् कदाचित् भवपद संज्ञे भवतः पर्याय प्रसज्यात् एका संज्ञा इति वचनात् नास्ति य उपद्येन संभवः एका संज्ञा इति कथनस्य सत्त्वात् अत्र सहैव तत्र संज्ञाद्वयस्य वशः न भवितुमर्हति इति विषये कैयटः अतीव शोभनं स्वकीयं विचारं प्रस्तौति पर्यायः प्रसज्येति इति विषये एक संज्ञा इति वचनात् अंग संज्ञायाः नित्ये बाधे प्राप्ते पर्यायार्थानुवृत्तिः अत्र एक संज्ञा इति पश्चात् अंग संज्ञायाः नित्य संज्ञायाः नित्ये प्राप्ते परात् नित्यं बलवती इति रूपे नित्ये प्राप्ते तो पर्यार्थानुवृत्तिः स्यात् एवं नियो न बाधितो भवति अनुवृत्तिश्च सफला भवति अत्र नियमः बाधितः न भवति अनुवृत्तिश्च सफला भवति न चु न पदान्त इत्यत्र सूत्रे भाष्यकारेण उक्तं वेतस्मान् इत्यस्य सिद्धे यथैव अन्यानि पदकार्याणि उपप्लवन्ते ऋत्वं जस्त्वं च एवं इदमपि उपप्लोष्यते भवसंज्ञा नामेति एवं रूपेण भाष्यकारेण तत्र शंकितं तत्र च पदं सत् भवसंज्ञं भवति इति विज्ञायते भवसंज्ञायां पदसंज्ञानुवृत्तौ भवसंज्ञया पदसंज्ञाया पद तत्र उच्यते भवसंज्ञायां पदसंज्ञायाम् अनुवृत्तौ अपि भवसंज्ञया पदसंज्ञायाः बाधाः पदकार्यनिवृत्तये अभ्युपगन्तव्यः इति भाष्यकारेण तत्र स्वीकृतम् ये तु अंगसंज्ञानुवृत्तौ पर्याय उक्तः इति विरोधः
तत्र च भ पदसंज्ञं सद्भसंज्ञं भवति इति विज्ञाते तादृशम् उक्तम्। भसंज्ञायां पदसंज्ञानिवृत्तौ अयि भसंज्ञाया पदसंज्ञायाः बाधः तत्र पदकार्यनिवृत्तये अभ्युपगन्तव्य इत्युक्तं वर्तते। अत्र किमस्ति? अत्र तु अंगसंज्ञानुवृत्तेः प्रयोजनान्तराभावात् पर्यायः भवितुमर्हति इत्यास्तादृशम् अत्र बाधः तथा नास्ति। पदसंज्ञानुवृत्तेस्तु भसंज्ञायाः भसंज्ञायां प्रयोजनं पदकार्यत्वं भसंज्ञायाः यथा स्यात्। पदसंज्ञानुवृत्तेस्तु भसंज्ञायां जातायां प्रयोजनं यत् पदकार्यत्वं वर्तते तत्र भसंज्ञायाः तत्र यथा स्यात् एतदर्थमुच्यते। एवं ततश्च न पदान्तेति स्थानिवत्व निषेधात् अकारलोपस्य तसौ मत्वर्थे इति भवसंज्ञां सत्यां पदत्व प्रयुक्त रुत्वाभावे वेतस्वान् इति सिद्ध्यति इति भाष्यकारेण प्रतिपादितम्। अर्थात् न पदान्त सूत्रेण स्थानिभावेन तत्र अकारस्य लोपस्य स्थानिभाव यदा भवति तसौ मत्वर्थे इति सूत्रेण भवसंज्ञां जातायां पदत्व प्रयुक्तं यत् रुत्वादि कार्यं तन्न भवति भसंज्ञाया पदसंज्ञायाः बाधात् तेन वेतो वानिति रूपेण न सिद्ध्यति वेतस्मान् इत्येव सिद्ध्यति। तत्र प्रतिपादितं कथमिति चेत् उच्यते भसंज्ञा विधौ पदमिति वर्तते। भसंज्ञा विधौ इति यद्यपि पदसंज्ञायाः तत्र अनुवर्तनं भवितुमर्हति तत्र अनुवृत्ति सामर्थ्यात् पूर्वं पदसंज्ञा प्रवर्तते तेन पदकार्यं भसंज्ञा भवति नान्यथा। तेन पदकार्यं भसंज्ञा भवति तेन पदकार्यं भसंज्ञा भवति नान्यथा। एतदावेचानुवृत्तेः प्रयोजनम्। अर्थात् तत्र भसंज्ञा विषये पदसंज्ञा विषये भसंज्ञा यथा स्यात् एतदर्थं तत्र पदकार्यं भसंज्ञा भवति नान्यथा। एतदेव चानुवृत्तेः प्रयोजनम्। किमनुवृत्तेः प्रयोजनं? यद् पदकार्यं भसंज्ञा भवेत् ततः प्रवृत्तया भसंज्ञया पदसंज्ञा बाध्यते। किन्तु यदा प्रवृत्ता भसंज्ञा भवति तदा तया तत्र पदसंज्ञायाः बाधा भवति इति कृत्वा तद्वृत्वादिकार्यं न भवति इति तात्पर्यम्। अत्र भाष्यकारः एका संज्ञा इति वचनान्नास्ति उपपद्येन संभव इत्यरूपेण तत्र प्रतिपादितम्। एतस्मिन् विषये अग्रे तत्र वदति कात्यायनः कर्मधारयत्वे तत्पुरुषग्रहणम् इति द्वितीयः दोषः। यदा अत्र अग्रे तत्पुरुषभेदः कर्मधारयः कर्मधारय भेदः द्विगुः तत्र अग्रे तत्र तादृशं प्रतिपादितं वर्तते। कर्मधारय संज्ञा कस्य भवति? तत्पुरुषः समानाधिकरणः कर्मधारयः इति सूत्रं वर्तते। कर्मधारयत्वे तत्पुरुषग्रहणं कर्तव्यं तत्पुरुषः समानाधिकरणः कर्मधारयः। तो समानाधिकरणः तत्पुरुषः यः भवति तस्य कर्मधारय इति संज्ञा भवति। एक संज्ञाधिकारात् तत्पुरुषस्य कर्मधारय इति संज्ञा न स्यात् अथवा कर्मधारय संज्ञया तत्पुरुष संज्ञायाः बाधः स्यात्। इति कथं? तत्पुरुषः समानाधिकरण कर्मधारय इति सूत्रं वर्तते। एक संज्ञाधिकारः अत्र वर्तते। अक्रियमाणे हि तत्पुरुषग्रहणे अनवकाशया कर्मधारय संज्ञा तत्पुरुष संज्ञां बाधयेत। अर्थात् एक संज्ञाधिकार यत् पक्षः यदा स्यात् तदा अक्रियमाणे हि तत्पुरुषग्रहणे अत्र तत्पुरुष इत्यस्य ग्रहणं न चेत् स्यात् तर्हि तत्पुरुषग्रहणे अग्रहणे अत्र अनवकाशया कर्मधारय संज्ञा तत्पुरुष संज्ञां बाधयेत। अतएव तत्र तत्पुरुष शब्दस्य ग्रहणं वर्तते। अन्यथा समानाधिकरणः कर्मधारय इत्येव सूत्रं स्यात्। अर्थात् यस्य तत्पुरुष संज्ञा वर्तते तत्र समानाधिकरणः यः तत्पुरुषः वर्तते कर्मधारय संज्ञा भवति। तो तत्पुरुष शब्दस्य ग्रहणं विनैव प्रसंगात् तत्पुरुष इत्यस्य ग्रहणं तत्र करणीयं स्यात्। पुनः तत्पुरुषः इत्यस्य ग्रहणं सूत्रे कथं कृतं? तत्पुरुष पदग्रहणम् अत्र तत्र एक तत्र उभयोः संज्ञयोः समावेशार्थम् अत्र तत्पुरुषः इति ग्रहणं वर्तते। अर्थात् यस्य पूर्वं तत्पुरुष इति संज्ञा भवति समानाधिकरणः यः समुदायः सः तत्पुरुष संज्ञकः तस्यैव कर्मधारय इति संज्ञा भवति। एवं रूपेण अत्र प्रतिपादितं तत्पुरुष ग्रहणे हि अनवकाशः कर्मधारय संज्ञा तत्र तत्पुरुष संज्ञां बाधयेत चेत् अत्र तत्पुरुष शब्दस्य ग्रहणं न स्यात्।
अग्रेपि तथा विचारः भवति। परवचने हि नियमानुत्पत्ते उभय संज्ञा भावः परम कार्य इति विषये अत्र उच्यते। अर्थात पर विषयेपि परवचने हि नियमानुत्पत्तेः यदा नियमः न स्यात् तर्हि उभय संज्ञा भावः अर्थात तत्र संज्ञा द्वयं तत्र प्राप्यते। उच्यते यस्य पुनः परम कार्यत्व नियमानुत्पत्तेः तस्य उभयोः संज्ञयोः भावः सिद्धः। उभयोः संज्ञयोः स्थितिर् तत्र भवितुमर्हति। कथं भवितुमर्हति? उच्यते पूर्वा तस्य कर्मधारे संज्ञा परा तत्पुरुष संज्ञा। कथमित्थमुच्यते? यत् पूर्वा तत्र कर्मधारे संज्ञा भवति परा तत्पुरुष संज्ञा भवति तत्र एवं सवक्षति कथयति। पूर्वकालैक सर्वजरत् पुराण नव केवलाः समानाधिकरणेन कर्मधारयः इत्येवं अत्र सर्वं कर्मधारे प्रकरणमनुकृत्य तस्यान्ते श्रितादिभिस्तत्पुरुषः इति तत्र आरंभ सामर्थ्यात् कर्मधारय संज्ञा परम कार्यत्वात् तत्पुरुष संज्ञा भविष्यति। एवं भगवता भाष्यकारेण अत्र तथा प्रतिपादितम्। अर्थात् पूर्वं तत्र पूर्वकाले सर्वजरत् पुराण नव केवलाः समानाधिकरणेन कर्मधारयः एतत् सूत्रस्य स्वरूपमस्ति। एवं सर्वं कर्मधारय प्रकरणम् अनुक्रम्य तस्यान्ते तत्र श्रितादिभिः तत्पुरुषः अद्वितीया श्रितादि तथात्यस्य प्राप्तापन्ने इत्यादि तत्र सूत्राणि स्युः। अनन्तरम् एतस्यात् आरम्भ सामर्थ्यात् एतेषां कर्मधारे संज्ञा भवति। परकार्यत्वात् तत्पुरुष संज्ञा भविष्यति। एवं तत्र उभयोः संज्ञयोः अत्र समावेशः भविष्यति। एतस्य विषये कैयटः कथयति यद्येवं समानाधिकरणस्य कथं तत्पुरुष संज्ञा सिद्ध्यति। उच्यते पाठक्रमाद् अर्थक्रमो बलीयान् इति रीत्या पूर्वं तत्पुरुषः इति कर्तव्यम् ततः द्वितीयादिति तत्पुरुष इत्यत्र च पूर्वकाल इत्यादीनि सूत्राणि एव तत्पुरुष संज्ञा विधीयते। अर्थात् पाठक्रमात् अर्थक्रमो बलीयान् पूर्वं तत्पुरुषः इति भवति अनन्तरं तत्र कर्मधारे संज्ञा भवति अनन्तरं तत्र तत्पुरुष इत्यस्य अनुवृत्तेः सत्त्वात् तस्मित्यत्र कर्मकाल इत्यादि सूत्राणि अनुवर्त्य तत्पुरुष संज्ञापि एतेषां भवितुमर्हति। एवं अत्र प्रतिपादितवान् कैयटोऽपि अग्रे विचारः भवति ननु यस्यापि एक संज्ञाधिकारः तस्यापि तनु संज्ञापूर्वका कर्मधारय संज्ञा भवितुमर्हति। अर्थात् यस्यापि एक संज्ञाधिकारः वर्तते तस्यापि पूर्वं तत्र तत्पुरुष संज्ञा भवति। तत्पुरुषः इति सूत्रमेव वर्तते अधिकारसूत्रम्। अत्र यानि सूत्राणि सन्ति येषां यत् कार्यं यैश्च यत् कार्यं भवति तत्पुरुष संज्ञा भवति। अतः कर्मधारय संज्ञा भविष्यति। अत्रापि न कश्चन दोषः एक संज्ञाधिकारपक्षेऽपि कथं अनुवृत्तिः क्रियते। तत्पुरुषः समानाधिकरणः कर्मधारे इत्यत्र अनुवृत्तिः भवति। पूर्वं तत्पुरुष संज्ञा अनन्तरं तत्पुरुष समानाधिकरणः तत्पुरुषः यः वर्तते तस्य कर्मधारे संज्ञा इति भवति। एवं एक संज्ञाधिकारेऽपि न दोषः। तत्र पूर्वं यः दोषः दत्तः आसीत् तं दोषं स्मारयति भाष्यकारः पर्यायः प्रसज्येत। अत्रापि पर्यायः प्रसज्येत। कदाचित् कर्मधारे संज्ञा स्यात् कदाचित् तत्पुरुष संज्ञा। एक कथम् एक संज्ञाति वचनात् एक संज्ञा इति कथनात् नास्ति यौ उपद्येन समवायः अर्थात् एक कालावच्छेदेन उभयोः तत्र एकस्य संज्ञाद्वयो न भवितुमर्हति। एतस्मिन् विषये तत्र तृतीयं दोषं प्रदर्शयति कात्यायनः। तत्पुरुषत्वे दिगुच ग्रहणम् तत्पुरुषत्वे दिगुच ग्रहणं कर्तव्यम् तत्पुरुषः दिगुश्च इति चकारः कर्तव्यः। अर्थात दिगोः अपि तत्पुरुष संज्ञा भवति। अत्र च दिगुश्च तत्पुरुषः दिगुश्च इति चकारः अत्र करणीयः भवति। चकारः कथं क्रियते किं प्रयोजनं चकार ग्रहणस्य तत्र भाष्यकारः प्रतिपादयति अक्रियमाणे हि चकार ग्रहणे अनवकाशात् दिगु संज्ञा तत्पुरुष संज्ञां वादयेत।
तत्र एक संज्ञाधिकार पक्षे चेत् चकारः तत्र तत्पुरुषः दिगुश्च तत्पुरुषः तस्य दिगु संज्ञा भवति चकारात् तत्पुरुषः दिगु भवति अर्थात् दिगु संज्ञा भवति चकारात् तत्पुरुष संज्ञकोऽपि भवति इति चकार ग्रहणस्य प्रयोजनं तत्र दीयते चेत् तत् चकार ग्रहणं न क्रियते तर्हि नवकाशात् दिगु संज्ञा तत्पुरुष संज्ञां बाधेत अर्थात् तत्पुरुष संज्ञैव न स्यात् किन्तु यदा परवचनं क्रियते अर्थात् प्राकाडारात् परं कार्यम् इति वचनं क्रियते तदा परवचने नियमानुपत्ते तत्र नियमः न स्यात् तर्हि उभय संज्ञाभावः संज्ञाद्वयं तत्र प्रसज्येत अतः अत्र परं प्राकाडारात् परं कार्यम् इत्येव सूत्रस्वरूपम् अस्तु आकडारादेका संज्ञैकस्वरूपं मास्तु इति प्रतिपादयति परवचनवाची एतस्मिन् विषये अत्र यस्य पुनः परम कार्य नियमानुपत्तेस्तयोः उभयोः संज्ञयोर्भावः सिद्धः कथं पूर्वा तस्य दिग् संज्ञा परा तत्पुरुष संज्ञा भवति कथम् एवं सवक्षत् तैतोत्तरपदसमाहारे च संख्या पूर्वो दिगुः इति सूत्रद्वयं वर्तते इत्येवं सर्वं दिगु प्रकरणम् अनुक्रमतस्यान्ते श्रितादिः तत्पुरुषः इति करणीयम् तेन तत्र आरम्भ सामर्थ्यात् पूर्वं दिग् संज्ञा भवति परकार्यात् तत्पुरुष संज्ञा भविष्यति अतः न कश्चन दोषः इत्यस्मिन् विषयेपि तत्र परकार्यवादी कथयति ननु च यस्यापि एक संज्ञाधिकारः तस्यापि तदुपसंज्ञापूर्वकादिक संज्ञा अर्थात् यः एक संज्ञाधिकारवादी वर्तते तन्मतेपि पूर्वं तत्पुरुष संज्ञा भवति अनन्तरं दिगु संज्ञा भवति न कश्चन दोषः कथं भवति अनुवृत्तिः क्रियते अर्थात् तत्पूर्वपदसमाहारे च संख्यापूर्वो दिगुः इत्यत्र तत्र अनुवृत्तिः तत्पुरुषः इत्यस्य क्रियते तेन अत्र अनुवृत्तिः क्रियते फलतः अत्र तत्पुरुष संज्ञा पूर्विका अत्र दिग् संज्ञा स्यात् अत्रापि न कश्चन दोषः अत्रापि स एव दोषः दीयते पर्यायः प्रसज्येत् अक्संज्ञाधिकारवचनात् नास्य यौपत्येन सम्भवः एवं विचारः अत्र स्वीकृतः वर्तते एतस्मिन् विषये अपरोपि दोषः एक संज्ञाधिकार पक्षे दीयते गति दिवः कर्म हेतुमत्सु च ग्रहणम् गति दिवः कर्म हेतुमत्सु च ग्रहणम् कर्तव्यम् अर्थात गति विषये उपसर्गाः क्रियायोगे गतिश्च अत्र चकारः कर्तव्यः यतोहि उपसर्गाणां तत्र प्रादीनां क्रियायोग उपसर्ग संज्ञापि भवति गति संज्ञा भवति एक संज्ञाधिकारिति पक्षे तत्र किं स्यात् पर्यायः प्रसज्येत् कदाचित् उपसर्ग संज्ञा स्यात् कदाचित् गति संज्ञा स्यात् इष्यते च संज्ञाद्वयम् अतः अत्रापि च ग्रहणं कर्तव्यम् उपसर्गाः क्रियायोगे च गतिश्च एवं रूपेण करणीयम् तत्र चकारः कर्तव्यः अक्रियमाणे हि चकारे अनवकाश उपसर्ग संज्ञा गति संज्ञां बाधेत एतदर्थम् अत्र चकारः करणीयः किन्तु परवचनं यदा स्वीक्रियते तर्हि नियमानुपत्तेः उभय संज्ञाद्वयं तत्र भवितुमर्हति यस्य पुनः परं कार्यत्वं नियमानुपत्तेः तस्योभयोः संज्ञयोर्भावः सिद्धः कथं पूर्वात् तस्य उपसर्ग संज्ञा भवति परा गति संज्ञा भवति अतः उभयोः संज्ञयोः तत्र स्थितिः भवितुमर्हति तत्र आरम्भ सामर्थ्यात् च उपसर्ग संज्ञा परकार्यात् च गति संज्ञा भविष्यति एवं रीत्या परवचनवादी सिद्धान्ते द्वयोः संज्ञयोः समावेशः भवितुमर्हति अथ च एका संज्ञा इति वादिपदे अत्र दोषः भवति यद्यपि अत्र एका संज्ञावादी कथयति यस्य ननु च यस्यापि एक संज्ञाधिकार तस्यापि उपसर्ग संज्ञा पूर्विका गति संज्ञा भवति कथम् अनुवृत्तिः क्रियते एवं रूपेण यः तर्कः अन्यत्र सर्वत्र उपस्थापितः स एव तर्कः अत्रापि दीयते तेन किन्तु तत्रापि स एव दोषः परवादिना दीयते पर्यायः प्रसज्येत एका संज्ञेति वचनात् नास्य यौपद्येन सम्भवः इति अत्र पुनः तत्र दोषं ददाति गति संज्ञापि अनवकाशः वचनात् भविष्यति यदि गति संज्ञापि अनवकाशः वर्तते
तस्यापि कश्चन अवकाशः नास्ति इति कृत्वा गतिसंज्ञापि वचनात् भविष्यति यथा उपसर्गसंज्ञा भवति, अतः दोषः नास्ति। तत्रापि पुनः देवते सावकाशः गतिसंज्ञा, गतिसंज्ञा तत्र सावकाशः वर्तते। क्व सावकाशः वर्तते? यत्र तस्य उद्देश्यस्य कुत्रापि उपसर्गसंज्ञा प्राप्ता नास्ति। केषां नास्ति? कुर्यादीनां। कुर्यादीनां गतिसंज्ञा भवति, तत्र न उपसर्गसंज्ञायाः प्राप्तिरसि कुत्रापि, फलतः तत्र गतिसंज्ञा सावकाशः। अतः गतिसंज्ञा सावकाशः, उपसर्गसंज्ञा अनवकाशः। तो अनवकाशः गति उपसर्गसंज्ञा सावकाशां गतिसंज्ञां बाधेत। तो प्रादीनां या गतिसंज्ञा उच्यते, प्रादीनां या गतिसंज्ञा सा तु अनवकाशः वर्तते। यतोहि गतिश्च इत्यत्र असत्यपि चकारे समावेशः सिद्ध्यति। गतिरित्यत्र योगे प्रादीनाम् अनुवृत्त्या गतिसंज्ञा विधीयते। तत्र वचनसामर्थ्यात् पर्याये लब्धे सति उपसर्गसंज्ञानुवृत्ति समावेशार्थः भविष्यति। समावेशश्च प्रणीतमभिषिक्तम् इत्यत्र अभिषिक्तम् इत्यत्र गतिस्वरः ऋणत्वं च प्रयोजनं तस्य द्रष्टुं शक्यते। एवं रीत्या अत्र तादृशः अत्र यः दोषः सः दोषः अत्र अपहृतः, अर्थात् प्रादीनां या गतिसंज्ञा सा अनवकाशः वर्तते। अनवकाशत्वात् तत्र उभयोः संज्ञयोः प्रति तत्र समावेशः भवितुमर्हति। एवं रीत्या गतिसंज्ञा विषये यद्यपि यः दोषः दत्तः आसीत् परकार्यवादिना, तस्य दोषस्य परिहारः अत्र सञ्जातः, किन्तु दिवः कर्म विषये यः विचारः स अवशिष्टः साम्प्रतं वर्तते। समयस्य अधिकत्वात् तत्र विरम्यते। तत्र परदिने तस्मिन् विषये पुनः विचारः भविष्यति। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।